संतंगाभितलं भद्याकोस सन्निभं तस्यान्ते शुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महान् अग्निरिस्वाद्यरिस्वदोमुखः सोऽग्रमुख्यवजन्निष्ठन्नाहारमजिरः कविः तिर्यगोतो मदसायिरस्मये सस्य सन्ततां सन्तापथं देहमापादतलमस्तकः तस्य मध्ये मण्डलिका अनेयोऽध्या व्यवसितः निरतो यद्मध्यत्वाधुद्दिल्लेकेव भास्वरा निवार सुखवत्तन्वेतेता भास्वतरूपमा तस्याधिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव सहस्रेन्द्र शोक्षरः परमस्वराट् राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम तद्ब्रह्म ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरो नमः। अन्तचरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्वंषट्कार स्वमिन्द्रत्वं रुद्रत्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः त्वन्ततापापो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्सुवरोम् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे अस्तु सदा शिवम्। कास्త నీళ్ళు వేసేలా చూపించాలి. లక్ష్మీం క్షీరసుందరరాజనయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్తమనితాం లోకైక దీపాంకురాం శ్రీమన్మందకటాక్ష